मुनित्रयं नमस्कृत्य विभाव्य च व्याकरणसिद्धान्तकौमुदीयं विरच्यते। गतपाठे अतोरोरप्लुतादप्लुते इति सूत्रस्य अर्थः दृष्टः। तत्र प्रथमयोः पूर्वसवर्णः इति सूत्रं प्राप्यते वा इति प्रश्नं कृत्वा नादिति इति सूत्रेण तस्य बाधः भवति। अतः तत्र पूर्वसवर्णदीर्घः न भवति। एवञ्च आद्गुणे एङः पदान्तादति इति पररूपे पूर्वरूपे शिवोर्च्यः इति रूपम् एतावत्पर्यन्तं कृतम्। अग्रे अतः इति तपरकरणं किमर्थम् इति अतोरोरप्लुतादप्लुते इति सूत्रे अतः इति वर्तते तपरकरणं। तकारः वर्तते चेत् तत्कालस्य एव ग्रहणम्। अतः अतः परस्य अतः रोः इत्यस्ति। अतः इति तपरकरणेन देवा अत्र इत्यत्र उत्पन्न भवति। देवाः अर्थात् देवास् बहुवचनं। ततः परं सकारस्य स्थाने ससजुषोरुः इति सूत्रेण ऋत्वे देवार् अत्र इति स्थिते अत्र दीर्घः वर्तते। आकारः दीर्घात् रुः वर्तते, तस्मात् ह्रस्वः आकारः अस्ति। एवञ्च अप्लुतात् अतः परस्य रोः इति उक्तत्वात् अत्र ह्रस्व अकारस्य अभावात् अतोरोरप्लुतादप्लुते इति सूत्रेण उत्वं न भवति। किन्तु अग्रे सूत्रमस्ति भो भगो भो पूर्वस्य योषि इति अग्रिमं सूत्रं। तेन सूत्रेण तत्र यकारः भवति, अग्रे लोपः भवति। देवा अत्र इति रूपं सिद्ध्यति। देवा अत्र इति रूपं कथं सिद्ध्यति इति अग्रे वयं जानीमः। सूत्राणि वर्तन्ते, किन्तु इदं सूत्रं तु न प्रवर्तते, अर्थात् उत्वं न भवति। अस्तु। एवञ्च देवा अत्र इत्येव। अति इति तपरः किम्? अतोरोरप्लुतादप्लुते इत्यत्र अति इति पदं नास्ति, किन्तु अति इति पदम् अनुवर्तते। अतः वृत्तिः आसीत् अप्लुतात् अतः परस्य रोः उः स्यात् अप्लुते अति। अतिपरे इत्युक्तम्। अतिपरे इति किमर्थम् उक्तम् इति चेत् श्वः आगन्ता इत्यत्र श्वस् आगन्ता तत्र ससशोरुः इत्यनेन सकारस्य स्थाने रेफे स्वर् आगन्ता। इदानीम् अतोरोरप्लुतादप्लुते इति सूत्रेण उत्वं न भवति। किमर्थम्? अतिपरे इत्युक्तम्। अत्र आकारः दीर्घः वर्तते, अतः उत्वं न। उत्वे अकृते पुनः अग्रिमेण सूत्रेण अत्र यकारः लोपः च भवतः, तस्मात् श्व आगन्ता इति रूपं सिद्ध्यति। अस्तु। अग्रे अप्लुतात् किम्? अतोरोरप्लुतादप्लुते इत्यस्ति। अप्लुतात् अतः परस्य इति वर्तते। एवञ्च अप्लुतात् इति पदं किमर्थम् अपेक्षितम्? अप्लुतात् यतः किमर्थमयं प्रश्नः इति चेत् तपरकरणं कृतमस्ति अत् इति। तपरकरणेन ह्रस्वस्यैव ग्रहणं भवति इति ज्ञायते। तपरः तत्कालस्य। एवञ्च तत्कालो नाम अत्र ह्रस्वः आकारः अस्ति, अतः ह्रस्वस्य भेदाः
प्लुतस्य वा ग्रहणं न भवति। एवञ्च तपरकरणेन एव ह्रस्वात् अकारात् परस्य इति ज्ञायते। पुनः अप्लुतात् इति पदं किमर्थम् इति प्रश्नः। आदौ तस्य उदाहरणं प्लुतस्य उदाहरणं दर्शयन्ति। एहि शुश्रोत अत्र स्नाहि। शुश्रोत इति कस्यचन नाम। वस्तुतः शुश्रोतस् इति सकारान्तं पदं कस्यचित् संज्ञा। एवञ्च शुश्रोतस् शुश्रोतस् अत्र इति वर्तते। अत्र शुश्रोत इत्यत्र अकारः तस्य प्लुतः इति शुश्रोतस् इति भवति। इदानीम् अत्र ह्रस्वः अकारः नास्ति। आदौ ससदशोरुः इत्यनेन रुत्वं शुश्रोतर् अत्र। इदानीं ह्रस्वः अकारः नास्ति इति कारणेन तदप्लुते सूत्रेण उत्वं न भवति, किन्तु अग्रिमेण सूत्रेण यकारे लोपे च कृते शुश्रोत अत्र इति रूपम्। अस्तु, आगच्छ शुश्रोत अत्र स्नानं करोतु इति अर्थः वाक्यस्य। इदानीम् एवञ्च अत्र उत्वं न भवेत्, तस्मात् अप्लुतात् इति उक्तम्। किन्तु प्रश्नः कः, अप्लुतात् इति पदमपि मास्तु। अतः इति कथनेन एव दीर्घस्य प्लुतस्य च व्यावृत्तिः भवति इत्यतः पुनः अप्लुतात् इति पदं व्यर्थं सूत्रे इति चेत् न व्यर्थं नास्ति। किमर्थं व्यर्थं न इति चेत् प्लुतविधायकं सूत्रं त्रिपाद्यां वर्तते। इदं सूत्रम् अर्थात् अतोरोरप्लुतादप्लुते इति सूत्रं षष्ठे अध्याये अस्ति। एवञ्च अतोरोरप्लुतादप्लुते इति सूत्रदृष्ट्या प्लुतः असिद्धः। प्लुतविधायकसूत्राणि त्रिपाद्यां वर्तन्ते। अतोरोरप्लुतादप्लुते इति सूत्रं षष्ठे अध्याये अस्ति। एवञ्च प्लुतः अस्य दृष्ट्या अतोरोरप्लुतादप्लुते इति सूत्रदृष्ट्या असिद्धः। अर्थात् अत्र प्लुतः कृतः चेदपि प्लुतः अस्ति इति इदं सूत्रं न जानाति। प्लुतविधायकं सूत्रं त्रिपाद्यम् अस्ति इति कारणेन शुश्रोत इत्यत्र प्लुतः कृतः चेदपि प्लुतः अस्ति इति अतोरोरप्लुतादप्लुते सूत्रं न जानाति। अतः असिद्धत्वात् तपरकरणेन व्यावृत्तिः न भवति। तपरकरणेन दीर्घस्य व्यावृत्तिः भवति। दीर्घः सिद्धः, अतः दीर्घस्य व्यावृत्तिः भवति, किन्तु प्लुतस्य व्यावृत्तिः न भवति। प्लुतः असिद्धः इति कारणात् तस्मात् पुनः अप्लुतात् इति पदं योजितम्। पदे योजिते असिद्धत्वं नास्ति। साक्षात् अप्लुतात् इति कथनसामर्थ्यात् असिद्धत्वं नास्ति। यदि अप्लुतात् इति पदं नास्ति तर्हि प्लुतः असिद्धः इति कारणेन एहि शुश्रोत इत्यत्रापि उत्वं स्यात्। अतः अप्लुतात् इति पदं सूत्रे अपेक्षितम्। तदेव उच्यते अत्र अप्लुतात् किम् एहि शुश्रोत अत्र स्नाहि। प्लुतस्य असिद्धत्वात् अतः परोऽयं। प्लुतस्य त्रिपाद्यां विद्यमानत्वात् असिद्धत्वात् अतः परः अयम्। अयं रेफः अत्र शुश्रोतर् इत्यत्र रेफः ह्रस्व आकारात् परः एव अस्ति सूत्रदृष्ट्या। तस्मात् उत्वं प्राप्तं तन्निवारणात् इति पदं सूत्रेऽस्मिन् योजितम्। एवञ्च अप्लुतात् इति विशेषणे तु
अप्लुतात् इति पदं योजितं चेत् तत्सामर्थ्यात् अप्लुतात् इति विशेषणसामर्थ्यात् न असिद्धत्वम् असिद्धत्वं नास्ति सिद्धत्वं भवति एवञ्च इदानीं प्लुतः वर्तते इति कारणात् अत्र उत्तन्न भवति तदा अग्रिमेण सूत्रेण यकारे लोपे च कृते सुश्रोत इति रूपं सिद्ध्यति अस्तु प्रश्नः अस्ति देवा अत्र इत्यत्र सवर्णदीर्घः किमर्थं न देवाः अत्र एवं वदिष्यामि आदौ केन लोपः इति जानीमः चेत् तदा सवर्णदीर्घसन्धिः किमर्थं न इति ज्ञायते अतः तत्तु अग्रे अस्ति देवा अत्र इति विषये प्रक्रियां वक्तुं सूत्रम् उत्तरत्र वर्तते तदा एव वदिष्यामि अस्तु एवञ्च तपर इति विशेषणे तु तत्सामर्थ्यात् न असिद्धत्वं तपरकरणस्य तु न सामर्थ्यम् अत्व इति तपरकरणं कृतमस्ति खलु तेनैव प्लुतस्य निवृत्तिः भवेत् इति न तपरकरणस्य तु न सामर्थ्यं दीर्घनिवृत्त्या चरितार्थत्वात् तपरकरणस्य व्यर्थता तु नास्ति तपरकरणेन दीर्घस्य निवृत्तिः भवति अतः असिद्धस्य प्लुतस्य निवृत्तिः तपरकरणेन न भवति एवञ्च प्लुतस्य निवृत्तिः भवेत् चेत् यत्नः कश्चन कर्तव्यः एव अतः अप्लुतात् इति पदं सूत्रे योजितम् एवमेव अप्लुते इति पदस्य विषयेपि अतोरोरप्लुतात् अप्लुते इति पदमस्ति अप्लुते इति पदं किमर्थम् इति चेत् तत्रापि इदमेव उत्तरम् अति इति तपरकरणेन न सिद्ध्यति प्लुतस्य असिद्धत्वात् यदि प्लुतस्यापि व्यावृत्तिः इष्टा तर्हि अप्लुते इति वक्तव्यमेव किम् उदाहरणम् इति चेत् तिष्ठतु पय अग्निदत्त अत्र पयस् इति पदं पयस् अग्नि पयस् अग्नि ततः परं ससजुषोरुः इत्यनेन पयर अग्नि इदानीम् अतोरोरप्लुतादप्लुते इति सूत्रेण उत्पन्न भवति किमर्थम् अप्लुते अति इत्युक्तम् अयम् अकारः प्लुतः अतः उत्वे अकृते अग्रिमेण सूत्रेण यकारे लोपे च तिष्ठतु पय अग्निदत्त इति रूपं सिद्ध्यति प्लुतः केन अत्र इति चेत् पूर्वम् अस्माभिः सूत्रं पठितमस्ति गुरोरनृतोऽनन्त्यस्याप्येकैकस्य प्राचाम् इति एकं सूत्रम् अधीतं तेन सूत्रेण इत्यत्र अकारस्य प्लुतः तदेव अत्र लिखितं गुरोरनृतः इति प्लुतः अस्तु इत्येवं दलकृत्यं सूत्रस्थ पदानां दलानां कृत्यं प्रयोजनं प्रदर्शितम् अग्रिमं सूत्रं सम्बद्धम् अतोरोरप्लुतादप्लुते इत्यनेनैव सम्बद्धं हषि च इति अप्लुतात् अतः परस्य रोः उः स्यात् हषि इदानीं हषि परे पूर्वं मया सर्वेषां तत्र किं किं कार्यं भवति इति दर्शितमस्ति हषि परे उक्तं किं भवति किम् उदाहरणम् इति सर्वं प्रदर्शितमस्ति अतः उदाहरणानि तत्र चिन्तयन्तु तत्र केवलं सूत्रस्य अर्थमेव वदामि एकम् उदाहरणम् अत्र भवति तावदेव वदिष्यामि अप्लुतात् अतः परस्य रोः उः स्यात् हषि हषि परे उत्वं विधीयते उदाहरणार्थं शिवस् वन्द्यः सकारस्य ऋत्वे शिवर् वन्द्यः इदानीम् अप्लुतात् अतः शिव इत्यत्र विद्यमानः अकारः प्लुतः न ह्रस्वः वर्तते
तस्मात् परस्य रोः अत्र अस्ति तस्य उत्वं भवति हसि परे वकारः हस् प्रत्याहारे अन्तर्भवति अतः रोः उकारे कृते शिव उ वन्द्यः ततः गुणसन्धिः आद्गुणः इत्यनेन अकारः उकारः अनयोः स्थाने ओकारे शिवो वन्द्यः इति रूपम् अस्तु ततः रोः इति उकार अनुबन्धग्रहणात् नेह इत्यस्ति मया पूर्वमुक्तमासीत् तत्र रेफः द्विविधः वर्तते एकः रुः इति व्यवह्रियते रुः नाम सकारस्य स्थाने यः आदिश्यते सः रुः इति व्यवह्रियते स्वाभाविकरेफः अपि अस्ति अर्थात् सकारस्य स्थाने न भवति रेफः एव भवति तादृश शब्दाः अपि संस्कृते वर्तन्ते अतः यत्र स्वाभाविकः रेफः सकारस्य स्थाने रुत्वं न भवति तत्र हसि च इति सूत्रमपि न प्रवर्तते तस्य उदाहरणम् अग्रे दत्तं तदेव अनेन वाक्येन उच्यते रोः इति उकार अनुबन्धग्रहणात् रु रोः इति वर्तते सूत्रे रु इत्युक्तम् उकारः अनुबन्धः अनुबन्धः इत्संज्ञकः वर्णः उकारस्य इत्संज्ञा अस्ति रु इत्यनेन ससदृशो रुः इति सूत्रं यत्र प्रवर्तते तत्रैव हसि च इति सूत्रं प्रवर्तते एवञ्च रोः इति अनुबन्धग्रहणात् इह न कुत्र न इति चेत् उदाहरणम् अस्ति प्रातरत्र प्रातर् इति रेफान्तम् अव्ययम् अतः प्रातर् अत्र ससदृशो रुः इति सूत्रं न प्रवर्तते तस्मात् ऋत्वस्य अभावात् हसि च इति सूत्रमपि न प्रवर्तते अतः प्रातर् अत्र प्रातरत्र किमपि सूत्रं नास्ति भ्रातर्गच्छ अत्रापि भ्रातृशब्दस्य हे भ्रातः इति सम्बोधौ सम्बोधने एकवचने इदं रूपम् अत्रापि गुणः कृतः अस्ति वस्तुतः भ्रातर् इत्यत्र भ्रातस् इति नासीत् भ्रातस् ततः परं सदृशो रुः इति न भ्रातर् इत्येव इदम् भ्रातृ इति ऋकारान्तं पदं ऋकारस्य स्थाने गुणः भवति अतः भ्रातर् इति सिद्ध्यते एवञ्च अत्र सकारः नास्त्येव साक्षात् रेफः अतः भ्रातर्गच्छ इत्यत्रापि गकारः हसि चेदपि अनेन सूत्रेण उत्वं न भवति तस्मात् भ्रातर्गच्छ इत्येव रूपम् अस्तु हसि च इत्यस्य बहूनि उदाहरणानि प्राप्यन्ते श्लोकेषु प्रसिद्धं सूत्रमिदं दरिद्रो यस्य को दरिद्रः नरो वित्तं नरः वित्तं नरो वित्तं को वा कः वा को वा बहवो दोषाः एवं बहूनि उदाहरणानि द्वयोः अपि अतोरोरप्रतादप्लुते हसि च इत्यस्य प्राप्यन्ते अग्रे प्रश्नः अस्ति वा सदृशो रुः इति त्रिपाद्यामस्ति कथम् अतोरोरप्लुतादप्लुते इति अन्यत् तेन रुक्तम् उत्तमम् प्रश्नः कः ससदृशो रुः इति सूत्रं त्रिपाद्यामस्ति अतोरोरप्लुतादप्लुते हसि च इति सूत्रद्वयमपि षष्ठे अध्याये अतः ऋत्वमेव असिद्धं ससदृशो रुः इति सूत्रमेव असिद्धम् एवञ्च तत्सूत्रमाश्रित्य कथं षष्ठे अध्याये विद्यमाने सूत्रे प्रवर्तेते इति चेत् उत्तरं किम् अतोरोरप्लुतादप्लुते इति सूत्रे रोः इति उक्तमस्ति अर्थात्
ससजुषोरुः इति सूत्रेण यः रुः विधीयते तम् अनूद्य एव इदं सूत्रं लिखितमस्ति। अतः रोः उः रु इति पदं प्रयुक्तं सूत्रे। रु कुत्र अस्ति अष्टाध्याय्याम् इति ससजुषोरुः इत्यत्रैव अस्ति। अतः साक्षात् रोः इति पदं प्रयुक्तम् अस्मिन् सूत्रे इति कारणात् ससजुषोरुः इति सूत्रम् अतोरोरप्लुतादप्लुते हसिज अनयोः विषये न असिद्धम्, अनयोः कृते न असिद्धम्। यथा अप्लुताद् इति पदं प्रयुक्तम् इति कारणात् प्लुतः न असिद्धः इति उच्यते, एवम् अतोरोः इति पदं प्रयुक्तम् इति कारणात् ऋत्वं न असिद्धम् इति स्वीक्रियते। अतः अत्र क्लेशो नास्ति। नरो वा कुञ्जरो वा एवं सत्यम्। अत्रापि हसिज इत्यनेन बहूनि उदाहरणानि श्लोकेषु एतस्य प्राप्यन्ते हसिज इत्यस्य। अस्तु, अग्रिमं सूत्रम्। अनेन सूत्रेणेव लोपः यकारः भवति, ततः परं लोपः भवति। पूर्वं यत् उदाहरणम् आसीत्, देवा अत्र इति उदाहरणमासीत्, तत्र लोपः भवति इत्युक्तम्। एवं सुस्रोत अत्र सर्वत्रापि लोपस्य कारणम् इदं सूत्रं गो भगो अगो पूर्वस्य योषि इति। कः अर्थः? तत्र वाक्यमस्ति देवास् इह इति स्थिते ऋत्वं। देवास् इह इति उदाहरणं स्वीकृतम्। देवास् इह ससजुषोरुः इति सूत्रेण ऋत्वं देवार् इह। इदानीम् अग्रिमं सूत्रं भो भगो अघो अपूर्वस्य योषि। एतत् पूर्वकस्य रोः। एतत् पूर्वकः इत्युक्तम्। एतत् इत्यनेन कस्य ग्रहणं? भो। भोस् इति सकारान्तः निपातः संबोधने भो राम, हे राम इति वक्तुं भो राम इत्यपि प्रयोगः शक्यते। अर्थात् संबोधने अयं निपातः वर्तते। एवम् अन्येपि भोस् भगोस् अघोस् इति त्रयः सकारान्ताः अव्ययानि इति वक्तुं शक्नुमः। पुनः अपूर्वस्य अकारपूर्वस्य यकारस्य अपूर्वस्य रोः भोस् इत्यस्य भो पूर्वस्य इति वदामि। भो पूर्वस्य अर्थात् भो ऋ इति अस्ति चेत्, अथवा भगो पूर्वस्य भगो ऋ इति वर्तते चेत्, एवम् अघो पूर्वस्य अघो। पुनः अपूर्वस्य उदाहरणं देवास् इह। देवार् इति कृते रेफात् रोः प्राक् अकारः अस्ति, अत्र दीर्घः वर्तते। अ इति सूत्रे अस्ति, दीर्घस्यापि ग्रहणं भवति। एतत् पूर्वकस्य रोः किं भवति? यादेशः स्यात् रोः यकारादेशः भवति अशिपरे। अतः रेफस्य स्थाने यकारः भवति। देवार् इह इति वर्तते। रेफस्य स्थाने यकारे कृते देवायु इह इति रूपम्। देवायु इह। अस्तु, ततः लोपशाकल्यस्य इति सूत्रं पूर्वं पठितमस्माभिः। अवर्णपूर्वयोः यवयोः पदान्तयोः यवयोः लोपः भवति अशिपरे इति। तेन सूत्रेण यकारस्य लोपे देवा इह इति रूपम्। अस्तु, देवास् इह ससजुषोरुः इति ऋत्वे देवार् इह
भो भगो भो पूर्वस्य योषि इत्यनेन रोः यकारादेशे देवा इह ततः परं लोपः शाकल्यस्य इति एचोयवायावः इत्यत्र अस्माभिः इदं सूत्रं पठितम् एवञ्च तेन सूत्रेण यकारस्य लोपे देवा इह इति रूपं सिद्ध्यति इदानीं पूर्वं प्रश्नः कृतः अत्र सन्धिकार्यं किमर्थं न भवति देवा अत्र इति उदाहरणे सवर्णदीर्घसन्धिः प्राप्यते देवा अत्र इति उदाहरणे गुणसन्धिः प्राप्यते एवञ्च गुणसन्धिः किमर्थं न भवति अत्र इति प्रश्ने उत्तरं सरलमस्ति लोपश्चाकल्यस्य इति सूत्रं त्रिपाद्यां वर्तते सन्धिसूत्राणि गुणसन्धिसूत्रं सवर्णदीर्घसन्धिसूत्रं सर्वमपि षष्ठे अध्याये अस्ति असिद्धत्वात् लोपश्चाकल्यस्य इति सूत्रस्य अत्र सन्धिकार्यं न भवति अतः देवा इह इत्येव पुनः गुणसन्धिर्नास्ति एवं देवा अत्र इत्यस्मिन् उदाहरणेपि सवर्णदीर्घसन्धिः न भवति अस्तु एवम् अस्यापि बहूनि उदाहरणानि प्राप्यन्ते भोभो इत्यपि प्रसिद्धं सूत्रं नाम अपूर्वस्य उदाहरणानि बहूनि प्राप्यन्ते तदर्थं तत्र अर्जुन उवाच इति भवति गीतायां कथम् अर्जुन उवाच इति रूपं सिद्ध्यति अनेनैव अर्जुनस् उवाच ससोषोरुः अर्जुनर् उवाच ततः परम् अकार अपूर्वः उ इति अश् तस्मात् अर्जुनयु उवाच इति रोः यकारः भवति अतः लोपश्चाकल्यस्य इति सूत्रेण यकारस्य लोपे अर्जुन उवाच इति रूपम् अस्तु एवं जनाः गच्छन्ति जना गच्छन्ति जना आकारः अतः लोपः भवितुमर्हति अश् अश् तत्र हयवरट्लण्यमगणनं च भञ् घटदश् जबगडदश् एते वर्णाः वर्तन्ते अस्तु तर्हि पूर्वत्रासिद्धस्य अपवादः अन्यत्रापि भवन्ति वा एवं पूर्वत्रासिद्धम् इति सामान्यसूत्रं तस्य एतादृशस्थाने अपवादाः सन्ति अन्येपि वर्तन्ते एव यतः यत्र एवं पूर्वत्रासिद्धस्य बाधः भवेत् चेत् एवं विशेषेण किमपि वक्तव्यं भवति यथा अत्र रोः इति पदं प्रयुक्तम् अथवा अप्लुतात् इति पदं प्रयुक्तम् एवं विशेषेण उच्यते चेत् तदा पूर्वत्रासिद्धम् इति सूत्रस्य बाधः भवति अस्तु अग्रे अशि किम् अत्र अशि इति पदं प्रयुक्तम् अशि परे एव यकारः इत्युक्तम् अशनाश्चेत् किं भवति उदाहरणं देवाः सन्ति यकारादेशः न भवति एवञ्च देवास् सन्ति वस्तुतः अत्र कथं भवति प्रक्रिया देवास् सन्ति ससोरुः देवार् सन्ति ततः परं विसर्गः देवाः सन्ति ततः विसर्जनीय वा शरि इत्यस्ति विसर्जनीयस्य सः इत्यनेन पुनः विसर्गस्य सकारे देवाः सन्ति इति रूपम् एवञ्च अत्र सकारः अश्न इति कारणात् भो भगो पूर्वस्य योषु इति सूत्रेण यकारादेशः न भवति अस्तु एवञ्च अग्रिमपङ्क्तिः यद्यपि इह इत्यस्ति अत्र कः प्रश्नः इति चेत् देवाः सन्ति इत्यत्र एव इह नाम देवाः सन्ति इत्यस्मिन् उदाहरणे देवास् सन्ति ततः परं देवार सन्ति इति भवति
इदानीं किमुच्यते यद्यपि इह यत्त्वस्य असिद्धत्वात् विसर्गः लभ्यते इति उक्तम् एवञ्च यत्त्वं भोपघो अघो अपूर्वस्य योषि इति अष्टमे अध्याये तृतीये पादे वर्तते विसर्गविधायकं खरवसानयोः विसर्जनीयः इति सूत्रस्य संख्या का अस्ति खरवसानयोः विसर्जनीयः इति सूत्रम् अष्टमे अध्याये 8.3 तृतीय पादे 15 तमं सूत्रम् अस्तु इदानीं किमुच्यते अत्र चेत् अशि इति मास्तु तर्हि कः दोषः इति प्रश्नः देवाः सन्ति इत्यत्रापि यकारादेशः स्यात् तेन देवा सन्ति इति रूपं भवति देवाः सन्ति इति रूपं न स्यात् इति अयमेव दोषः इति चेत् न तथा वक्तुं न शक्यते किमर्थम् इदानीम् अशि इति पदं नास्ति इति चिन्तयन्तु तदा किं भवति देवार् सन्ति इत्यस्ति रेफस्य स्थाने यकारादेशे देवाय सन्ति इति भवति इदानीं वस्तुतः इदानीं दोषः न भवति किमर्थं भोभको अखो अपूर्वस्य योषि इति सूत्रम् अष्टमे अध्याये तृतीये पादे 17 सूत्रम् किन्तु खरवसानयोः विसर्जनीयः येन सूत्रेण विसर्गः भवति तत्सूत्रं वर्तते 15 तस्मात् अत्र यकारादेशः कृतः चेदपि खरवसानयोः इति सूत्रदृष्ट्या भोबघो अघो योषि इति सूत्रम् असिद्धम् अतः यकारादेशे कृते अपि यकारः असिद्धः इति कारणात् विसर्गः भवत्येव किञ्च पुनः देवाः सन्ति इत्येव रूपं भवेत् अस्तु भोभघो अघो अपूर्वस्य योषि इत्यस्मिन् सूत्रे अशि इति पदं नास्ति चेत् कः दोषः इति प्रश्नः अत्रापि यकारादेशः भवति खलु इति उत्तरं दत्तं देवाः सन्ति इति रूपं स्यात् इति तथा न भवति किमर्थं यकारादेशे कृते अपि इदं सूत्रम् असिद्धं खरवसानयोः इति विसर्गविधायकसूत्रदृष्ट्या भोबघो इति सूत्रम् असिद्धम् इति कारणात् खरवसानयोः इति सूत्रमेव प्रवर्तते नाम यकारादेशे कृते अपि अत्र खरवसानयोः इति सूत्रेण पुनः विसर्गः भवत्येव यत् देवाः सन्ति इति रूपं सिद्ध्यति अग्रे देवाः सन्ति इति पुनः वाशरीत्यनेन भवितुमर्हति विसर्जनीयस्य सहायतेन अतः अशि इति कथनं व्यर्थमेव इति चेत् न किमर्थं व्यर्थं न इति चेत् यद्यपि यत्त्वस्य असिद्धत्वात् यत्त्वस्य नाम भोबघो अघो अपूर्वस्य योषि इत्यनेन विधीयमानस्य यकारस्य असिद्धत्वात् कस्य दृष्ट्या असिद्धत्वं खरवसानयोः विसर्जनीयः इति विसर्गविधायकसूत्रदृष्ट्या असिद्धत्वात् विसर्गः लभ्यते यकारः नास्ति इति कारणेन तस्य दृष्ट्या विसर्गः भवति तथापि किं विसर्गस्य स्थानिवद्भावेन ऋत्वात् किमुच्यते विसर्गे कृते अपि स्थानिवत् आदेशः इति पूर्वमुक्तम् आदेशः स्थानिवद् भवति विसर्गे कृते अपि विसर्गे ऋत्वम् आनेतुं शक्यते स्थानिवद् भावेन अतः स्थानिवद् भावेन ऋत्वे आनीते
पुनः भो भगो भो पूर्वस्य योषि इत्यनेन यकारादेशः स्यात् विसर्गस्य स्थाने यकारः स्यात् स्थानिवद्भावेन अतः अशि इति पदम् अपेक्षितमेव विसर्गे कृते अपि यत्वस्य असिद्धत्वात् विसर्गे कृते अपि विसर्गस्य स्थानिवद्भावेन ऋत्वम् आनीय पुनः यत्वं स्यात् अतः भो भगो अघो अपूर्वस्य योषि इत्यत्र अशि इति पदम् अपेक्षितमेव स्थानिवद्भावेन ऋत्वाद् यत्वं स्यात् न हि अयम् अल्विधिः अल्विधिः इत्यस्ति खलु स्थानिवत् आदेशः अनल्विधौ अल्विधौ स्थानिवद्भावः नास्ति इति उक्तम् एवञ्च रेफस्य स्थाने खलु विसर्गः भवति इति चेत् रोहो इति समुदायरूपाश्रयणात् एवञ्च स्थानिवद्भावेन ऋत्वम् आनीयते किमर्थं भो भगो अघो अपूर्वस्य योषि इत्यत्र रोः यकारादेशः रेफस्य यकारादेशो न समुदायः वर्तते ऋ उ रु रोः इति पदं प्रयुक्तम् अतः अयं रोः आदेशः इत्यतः स्थानिवद्भावेन ऋत्वम् आनीयते ऋत्वम् इति अल्विधिः नाम वर्णाश्रयः विधिः एकं वर्णम् आश्रित्य विधिः प्रवर्तते सः अल्विधिः भवति रु इति समुदायमाश्रित्य प्रवर्तमानः अयं विधिः अतः अल्विधित्वं नास्ति तस्मात् स्थानिवद्भावेन ऋत्वमानीय देवाः सन्ति इत्यत्र विसर्गस्य पुनः यकारादेशः प्राप्येत अतः भो भगो अघो इत्यस्मिन् सूत्रे अशि इति पदम् अपेक्षितमेव इति इत्ययं विषयः तत्र उक्तः अस्तु पुनः वाक्यं पठामि यद्यपीह यत्वस्य असिद्धत्वात् विसर्गो लभ्यते खरवसानयोः इति शास्त्रदृष्ट्या असिद्धत्वात् विसर्गः लभ्यते तथापि विसर्गस्य स्थानिवद्भावेन ऋत्वात् यत्वं स्यात् न हि अयम् अल्विधिः रोः इति रूपाश्रयणात् समुदायः आश्रितः भो भगो इत्यस्मिन् सूत्रे एवञ्च अशि इति किमर्थम् इति एतावता चर्चितम् अग्रे भोस् भगोस् अघोस् इति सकारान्ताः निपाताः तद् आरम्भे मया उक्तं भो भगो इत्यत्र विद्यमानाः एते त्रयः निपाताः सकारान्ताः तेषां रोः यत्वे कृते भोस् इति वर्तते ससजुषोरुः इत्यनेन ऋत्वं भो ऋ इति भवति ततः यकारे कृते भोयु इति स्थिते इदानीम् अग्रिमं सूत्रम् एकं पदं योजयामः भोयु अत्र अस्ति भोयु अच्युत अस्तु इदानीम् अग्रिमं सूत्रं व्योः लघु प्रयत्नतरः शाकटायनस्य कः अर्थः पदान्तयोः वकार यकारयोः लघूच्चारणौ वयौ वा स्तः अशि परे पदान्तयोः वकार यकारयोः भोस् इत्यस्य पदत्वं वर्तते च भोयु इत्यपि पदमेव भो इति पदं पदान्तयोः वकार यकारयोः अस्मिन् उदाहरणे पदान्ते यकारः अस्ति तस्य स्थाने लघूच्चारणौ वयौ वा स्तः लघूच्चारणः यकारः भवति इति उच्यते भोयु इत्यस्ति यकारस्य स्थाने लघूच्चारणः यकारः भवति लघूच्चारणो नाम कः इति अग्रिमा पंक्तिः वर्तते तत्र वदामि किन्तु लघूच्चारणः यकारः भवति अशि परे विकल्पेन इति सूत्रस्य अर्थः
लघुच्चारणो नाम कः इति चेत् पंक्तिः अस्ति यस्य उच्चारणे जिह्वाग्र उपाग्र मध्य मूलानां शैथिल्ये सः लघुच्चारणः। यस्य वर्णस्य उच्चारणे जिह्वाग्रादीनां जिह्वायाः अग्रस्य मध्यस्य मूलस्य च प्रयोगः भवति वर्णोच्चारणकाले। क ख ग घ ङ इत्यादीनाम् उच्चारणकाले जिह्वायाः मूलम् उपयुज्यते। एवं मूर्धन्यः वर्णः चेत् जिह्वा मध्यस्य उपयोगः भवति। एवं तत्र जिह्वाग्रस्य त थ द थ न इत्यादीनाम् उच्चारणकाले जिह्वाग्रस्य उपयोगः भवति। एवं जिह्वायाः उपयोगः क्रियते वर्णोच्चारणकाले। यदा एतेषां जिह्वाग्रादीनां शैथिल्यं भवति, नाम यावान् स्पर्शः भवेत् तावान् स्पर्शः तत्र न भवति, तदा शैथिल्यम् इति व्यवहारः। एवञ्च य भो यु इति उच्चारणकाले यावान् स्पर्शः भवति, तत् चलनं भवति जिह्वायाः, तावच्चलनं लघूच्चारणयकारस्य उच्चारणकाले न भवेत्। भोय् भोय् भोयु न भोय् एवञ्च कश्चन उच्चारणे भेदः वर्तते। य इत्यस्य उच्चारणे पुनः लघूच्चारणयकारस्य उच्चारणे कश्चन भेदः वर्तते। अतः यकारस्य स्थाने लघूच्चारणः यकारः भवति इति शाकटायनस्य मतम्। अतः शाकटयोः लघुप्रयत्नतरः शाकटायनस्य इति उक्तम्। तस्मात् विकल्पेन पदान्तयोः वकारयकारयोः लघूच्चारणौ वयौ स्तः। लेखने कोऽपि भेदः न ज्ञायते। किमर्थं? लघूच्चारणयकारस्य लेखनार्थं अन्यः कोऽपि वर्णः नास्ति, य इत्येव लिख्यते, किन्तु उच्चारणे एव भेदः। अतः लघूच्चारणे यकारे आदिष्टे अपि द्रष्टुं समानं रूपमस्ति। पूर्वमपि भोयु अच्युत इति आसीत्, इदानीमपि यकारः दृश्यते, किन्तु अयं यकारः लघूच्चारणः यकारः, उच्चारणे भेदः भवति। भोय् भोय् अच्युत इति सिद्ध्यति। यस्योच्चारणे जिह्वाग्रोपाग्रमध्यमूलानां शैथिल्यं शिथिलता जायते सः लघूच्चारणः। लघूच्चारणौ वयौ भवतः अशिपरे वकारः अस्ति चेत् वकारादेशः भवति, यकारः वर्तते चेत् तत्र यकारादेशः। अस्तु, अग्रिमं सूत्रम् ओतो गार्ग्यस्य विकल्पेन इत्युक्तं। लघूच्चारणः यकारः विकल्पेन भवति इति ज्ञातम् अनेन सूत्रेण। यदि लघूच्चारणः यकारः न भवति तर्हि किम् इति चेत् अग्रिमं सूत्रम् ओतो गार्ग्यस्य ओकारात् परस्य पदान्तस्य अलघुप्रयत्नस्य यकारस्य नित्यं लोपः स्यात्। यकारस्य नित्यं लोपः कीदृशस्य यकारस्य? ओकारात् परस्य। ओकारात् परस्य न भवति, अत्र केवलम् ओकारात् परस्य यकारस्य, पुनः कीदृशस्य? पदान्तस्य, पदस्य अन्ते विद्यमानस्य अलघुप्रयत्नस्य। लघुप्रयत्नपक्षे लोपः नास्ति, लघुप्रयत्नः न आदिश्यते एव लोपः। अतः अलघुप्रयत्नस्य यकारस्य नित्यं लोपः। एवञ्च पक्षे लोपे कृते भो अच्युत इति रूपम्। एवञ्च रूपद्वयं सिद्ध्यति। एकत्र लघुप्रयत्नः यकारः, पक्षे यकारस्य लोपः ओतो गार्ग्यस्य इति सूत्रेण। अत्र गार्ग्यस्य इति कथनेन विकल्पो न, शाकटायनस्य इति आसीत् पूर्वं, योः लघुप्रयत्नतरः शाकटायनस्य, किञ्च विकल्पः इति अर्थः स्वीकृतः, वा इति पदं प्रयुक्तं।
किन्तु अस्मिन् सूत्रे वा इति पदं नास्ति, नित्यम् इति उक्तं। तर्हि गार्ग्यस्य इति किमर्थम् उक्तम् इति चेत् गार्ग्यग्रहणं पूजार्थं गौरवप्रदर्शनार्थमेव, न तु विकल्पार्थं। विकल्पः प्रयोजनं न गार्ग्यग्रहणस्य। नित्यमेव लोपः भवति, पूजार्थं गार्ग्यग्रहणं सूत्रे। अस्तु, अतः उदाहरणम् अग्रे भवति। भो अच्युत इति उदाहरणं। लघुप्रयत्नपक्षे भो अच्युत इति द्वितीयम् उदाहरणं। रूपद्वयं सिद्ध्यति। पदान्तस्य किं? पदान्तस्य यकारस्य लोपः इत्युक्तम्। अपदान्ते किं भवति? यकारस्य लोपः न भवति। तोयम् इत्यत्र यकारः ओकारात् यकारः वर्तते, पदान्ते नास्ति। अतः ओतो गार्ग्यस्य इत्यनेन यकारस्य लोपः न भवति। अस्तु, एवञ्च पूर्वं भो भगोः अपूर्वस्य इत्यत्र अपूर्वस्य उदाहरणं दर्शितं। ततः भोस् भगोस् अघोस् एतेषाम् उदाहरणम् आरब्धं। तत्र इतोपि सूत्रद्वयम् अस्ति। योर्लघुप्रयत्नकटायनस्य ओतो गार्ग्यस्य इति सूत्रद्वयं प्रवर्तते। अग्रिमं सूत्रमस्ति उञि च पदे इति। अवर्णपूर्वयोः पदान्तयोः यवयोः लोपः उञि परे। उञ् इति निपातः अव्ययं पूर्वमपि आगतम्। अवर्णपूर्वयोः, इदानीं सः इति पदमस्ति, तस्य सस् तस्मात् उञ् इति निपातः स उ इति। ससर्षोरुः स ऋ उ। अवर्णपूर्वयोः ततः भो भगो घो पूर्वस्य योषु इत्यनेन यकारः स य उ। अवर्णपूर्वः यकारः अवर्णपूर्वः। अवर्णपूर्वयोः पदान्तयोः यवयोः लोपः उञि परे। अतः उञ् इति निपातः परे वर्तते। अतः अस्य यकारस्य लोपे स उ इति रूपम्। लोपशाकल्यस्य तेन विकल्पेन लोपः भवति। अतः सूत्रान्तम् आरब्धम् उञि च पदे इति। देवा अत्र इत्यादौ विकल्पेन लोपः। अत्र नित्यं लोपः इष्टः, अतः अन्यत् सूत्रम् आरब्धम्। इदानीं प्रश्नः वर्तते पदे इति किमर्थम्? उञि च पदे इत्यस्ति, पदे इति सप्तमी, पदे परे इत्यर्थः। उञि पदे परे। पदे इति किमर्थम् इति चेत् तत्र किञ्चित् उदाहरणं दीयते। तन्त्रयुतं, तन्त्रे उतम् इति विभागः। तन्त्रे उतम् एतो यवायावः इत्यनेन अया तन्त्रय उतम् तन्त्रयुतम् इति रूपम्। अत्र उतम् इति इदं वेञ् धातोः रूपम्। वेञ् तन्तुसन्ताने इति कश्चन धातुरस्ति। वयति इति लट्लकारे एकवचने रूपं। तस्य धातोः क्त प्रत्यये कृते उतम्, गम् धातोः गतम्, एवं वेञ् धातोः उतम् इति रूपं भवति। तत्र वेञ् ञकारः वर्तते। तत्र वकारस्य स्थाने सम्प्रसारणं भवति, अर्थात् उकारः ततः परं पूर्वरूपं सर्वं भूत्वा उञ् इति रूपं सिद्ध्यति। वेञ् इत्यस्ति, अत्र लिखामि वेञ्। अत्र
उञ् इति भवति अस्य धातोः सद्यः प्रक्रिया मास्तु अग्रे प्राप्यते एव सम्प्रसारणादिकं भूत्वा उञ् इति रूपं भवति इदानीम् उञ् इति धातुः इदं अत्रापि उञ् इत्यस्त्येव उञि पदे इति अनुक्त्वा यदि उञि च इति एतावदेव सूत्रमस्ति चेत् तर्हि अयमपि उञ् एव इति कारणात् अस्मिन् परे अर्थात् तन्त्रे उतम् इत्यत्रापि यकारादेशे कृते एचोयवायावः इति अयादेशे कृते तन्त्रय उतम् इति जाते यकारस्य लोपः स्यात् तन्त्र उतम् इति रूपं स्यात् अतः पदे इति पदं प्रयुक्तं पदे इत्युक्ते तु अयं धातुः अस्य पदसंज्ञा नास्ति उञ् इति निपातस्य तु पदसंज्ञा वर्तते एवञ्च पदे इति कथनात् तन्त्रे उतम् इत्यत्र अनेन सूत्रेण लोपः न भवति तस्मात् पदे इति पदं प्रयुक्तम् च पदे किं तन्त्रयुतं वेञः सम्प्रसारणे रूपं वेञ धातोः सम्प्रसारणे कृते उ इति रूपं भवति प्रत्ययस्य तकारः अतः उत इति रूपम् इदानीं पुनः प्रश्नः पदे इति कथनेन तन्त्रयुतम् इत्यत्र यकारस्य लोपः न भवति इति भवद्भिरुच्यते किन्तु एका परिभाषा अस्ति का परिभाषा लक्षण प्रतिपदोक्तयोः प्रतिपदोक्तस्य लक्षण प्रतिपदोक्तयोः प्रतिपदोक्तस्य एव ग्रहणम् इति काचित् परिभाषा प्रतिपदोक्तं नाम यत् साक्षात् पठितं तत् प्रतिपद उक्तं भवति लक्षणं नाम लाक्षणिकम् अर्थात सूत्रेण सिद्धं चेत् तद् लाक्षणिकं किमपि सूत्रं प्रवर्तते तेन तत् रूपं सिद्ध्यति चेत् लाक्षणिकम् इदानीम् उञ् च पदे इत्यत्र उञ् इति साक्षादेव उक्तमस्ति इदं प्रतिपदोक्तम् उञ् इति कश्चन निपातः वर्तते तस्य ग्रहणम् इति ज्ञायते उञ् इति कथनेन वेञ धातोः अपि उञ् इति रूपं भवति तत्तु प्रतिपदोक्तं रूपं न लाक्षणिकम् अर्थात् सम्प्रसारणं कृत्वा वेञ् इति रूपं सिद्ध्यति लाक्षणिकं रूपं तत् अर्थात् किमपि सूत्रं प्रवर्तते तेन वेञ् इति रूपं सिद्धम् एवञ्च इदानीम् उञ् इति पदेन प्रश्नः कः उञ् इति पदम् अस्ति सूत्रे उञ् इत्यनेन द्वयोः ग्रहणं भवितुमर्हति कयोः उञ् इति निपातस्य ग्रहणं भवितुमर्हति निपातः प्रतिपदोक्तः यतः निपातानां पाठे अपि उञ् इत्येव अस्ति एवं वेञ् इत्यस्यापि ग्रहणं भवितुमर्हति वेञ् इत्यस्य यदा उञ् इति रूपं भवति एतस्यापि ग्रहणं भवितुमर्हति किन्तु वेञ् इत्यस्य उञ् इति रूपं तु लाक्षणिकं किमर्थं वेञ् धातोः सम्प्रसारणे कृते उञ् इति रूपं साक्षात् उञ् इति रूपं नास्ति अतः अनयोः कस्य ग्रहणम् उञ् इत्यनेन इति प्रश्ने एषा परिभाषा प्रवर्तते लक्षण प्रतिपदोक्तयोः प्रतिपदोक्तस्य एव ग्रहणं द्वयोः प्राप्तौ लाक्षणिकस्य प्रतिपदोक्तस्य च प्राप्तौ प्रतिपदोक्तस्य एव ग्रहणम् इति परिभाषायाः अर्थः एवञ्च उञ् इति पदेन द्वयोः प्राप्तौ वेञ धातोः उञ् इति यद् रूपमस्ति तस्य ग्रहणं न भवति निपातस्य उञः एव ग्रहणम् इति परिभाषया एव सिद्ध्यति अतः पदे इति पदं किमर्थं सूत्रे इति प्रश्नः तदा उच्यते यदि प्रतिपदोक्त परिभाषया अत्र उञ इति निपातस्य एव ग्रहणम् इति उच्यते तर्हि पदे इति पदम् अस्मिन् सूत्रे तस्य प्रयोजनं नास्ति तर्हि किमर्थम् अत्र उक्तम् अग्रिमसूत्रे तस्य प्रयोजनम् अस्ति अत्रैव पठितमस्ति अनुवर्तते अग्रिमे सूत्रे प्रयोजनम् उञित पदे इत्यस्मिन् सूत्रे पदे इत्यस्य प्रयोजनं नास्ति इति अङ्गीकर्तव्यं भवति
तदेव अस्ति अग्रिमा पंक्तिः यदि तु प्रतिपदोक्तो निपातः उञ् ग्रहीष्यते प्रतिपदोक्तः कथं ग्रहीष्यते परिभाषया लक्षण प्रतिपदोक्तयोः प्रतिपदोक्तस्य एव ग्रहणम् इति परिभाषया प्रतिपदोक्तः निपातः उञ् ग्रहीष्यते तर्हि उत्तरार्थम् अग्रिमसूत्रार्थं पदग्रहणम् अर्थात् अस्मिन् सूत्रे पदग्रहणस्य प्रयोजनं नास्ति इति वक्तव्यं भवति। परित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च व्याकरणसिद्धान्त कौमुदीयं विरच्यते।